मास द्वितीयाभिहित अभिषेकान्ते बिल्वपत्रदानकर्माणं क्रियते। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिआयुधं त्रिजन्म पापसंहारम् एकबिल्वदलं शिवार्पणमस्तु। त्रिशाखाय बिल्वपत्रे अच्छिद्रे कमले शुभे तव पूजा करिष्यामि। बिल्वपत्रं शिवार्पणं सर्वतुल्यकर्तारं सर्वतुल्यकपालनं सर्वतुल्यकहर्तारं बिल्वपत्रं शिवार्पणं काशीक्षेत्र निवासं च कालभैरवदर्शनं कोटिकन्या महादानं बिल्वपत्रं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापसंहारम् अघोर निरकं कुम्भं बिल्वपत्रं शिवार्पणं नमः शिवाय। गर्भदं सद्योजातं प्रपद्यामि सद्योजाताय वे नमो नमः। भवे भवे नाति भवे भव समं भवद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमो बलाय नमो बलब्रह्मधनथाय नमः सर्वभूतदमनाय नमः मनन्मनाय नमः घोरेभ्यः घोरेभ्यः घोर घोरत्रेभ्यः सर्वतः सर्वसर्वेभ्यः नमस्ते रुद्रभ्यः। ओं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ईशानं सर्वविद्वानम् ईश्वरं सर्वभूतानं ब्रह्माधिपति ब्राह्मणाधिपति ब्रह्मा शिवमेस्तु सदा शिव नमः शिवाय। त्र्यम्बकाय महाविनायक महारुद्रदेवताभ्य अद्य श्रावणमास शुक्लपक्ष द्वितीयाभिहित अभिषेक स्नान सन्तुष्ट हवः दुग्धजलेन स्नान सन्तुष्ट हव। अग्निज्योति ज्योति अग्नि स्वाहा सूर्य ज्योति ज्योति सूर्य स्वाहा अग्निवर्चे ज्योतिवर्चे स्वादिपधारे नमः। अद्य श्रावणमास शुक्लपक्ष द्वितीयाभिहित अभिषेक कर्म समय एषम अखंड प्रज्वलित महाविनायक पंचदेव शीर्षम समर्पयामि। दीपधारे नमः दीपं स्वाभो दीपदेवरूपस्थं कर्म साक्षेपण कृतं यावत् कर्म तावत् सुस्थिरो। राजा हंसासन गरुडासन हंसासन गरुडासन वृषवाहन गाजे ओम हर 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 महादेव। माला वनमाला रुणमाला धारी बोले रुणमाला धारी चंदन मृग मद चंदा केसर मृग मद चंदा भाले शुभकारी ओम हर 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 महादेव। पीताम्बर पीताम्बर व्याघामर अंगे बोले व्याघामर।